समस्तासो अस्य त्रिधा बुद्धो त्रिधघोरो रवितिमहो देवो मर्त्याम् आविवेश त्रिधाहितं परिविभुषमानं रविदेवासो एतमन्वविन्दन्न इन्द्र एकग्नो सूर्य एकञ्जयालभ्येनादि भक्तुसुवर्धया निष्ठलक्षुः एवा अरेघन्तिरदियात् समुद्राच्छतप्रदारि पुनानावचक्षे भेदस्य धारा अभिचाकशीमिः हिरण्ययोऽभ्येकसो मध्य आसाम्मा सम्यक् स्रवन्ति सरितो नभेना अन्दधेना मनसा पूयमानाः एते अरिघञ्चूर्मयो भेदस्य मृगा इव क्षिपणो रीभमानाः सिन्धोरिव प्राध्वनेषु घनासु वातप्रमियाः पतयन्ति जह्वाः भेदस्य धारा अरुघोरपाजी काष्ठा भिन्दन्नूर्मिभिः बिन्वमानः अभिप्रवन्त समने वनोभाः कल्याण्याः स्वयमानासो अग्निम् भेदस्य धाराः समिधो रसन्तता दुःखानो हृजति जातवेदाः कन्या इव वहतु मे तव अन्यञ्जना अभिचाकशीमि चन्द्रसो महासूयते तत्र गत्यो भेदस्य धारा अभितत्पवन्ते अभिरेखतसुष्टुतिम् अभियमाजीवसमासु भद्राद्रवीणानि धत्ता जीवन्यन्नयत देवतानो भेदस्य धारा मधुतत्पवन्ते धामन्दे विश्वं भुवनमधिश्रितमन्तः समुद्रे हृद्यन्तरायुगे अपामनीके समिधेय भेदस्य शिव मम धुमन्तन्त ऊर्मिम्मा पूर्वार्यारुद्रापसवः समिन्धतं पुनर्ब्रह्माणोत्पशुने भजज्ञैः एतेन त्वन्तान्वं वर्धाय सवासर्याः सन्तु यजमानस्य कामाः अग्ने समिधाः सप्तजिह्वाः सप्तरेखयाः सप्तधा प्रियाणि सप्तहोत्राः सप्तधात्वा जयन्ति सप्तयोनीरात्रेण स्वभृतेन समाः सर्वे परापत सुपूर्णा पुनरापत भद्रेऽप्तिक्रीणावः इखगोर्जग्गो शतक्रतो शतक्रातहुदेवाहुदेवानधृतानामये सुतोष्य अनिर्षिताये कुम्भ्योदर्भ्यो महन्ति पूर्णा सर्वे परापत सुपूर्णा पुनरापत भद्रेऽप्तिक्रीणावः इखगोर्जग्गो शतक्रतो स्वाहा अग्ने समिधाः सप्तजिह्वाः सप्तरेखयाः सप्तधामप्रियाणि सप्तहोत्राः सप्तधात्वा जयन्ति सप्तयोनीरात्रेण स्वभृतेन समाः शुक्रज्योतिश्च चित्रज्योतिश्च सत्यज्योतिश्च ज्योतिषमांश्च शुक्रश्च
परितपाश्चात्यगोहाः ईद्रेञ्च न्याद्रेञ्च सद्रेञ्च प्रतिसद्रेञ्च एतस्य संवेदस्य सफलाः एतस्य सत्यस्य ध्रुवश्च धरुणश्च धर्ता च विधारयाः एतादिच्च संयादिच्च सेनादिच्च सुखेनश्च अन्ये मित्रश्च दूरे अमित्रश्च गणाः ईदृक्षास एतादृक्षास उगुणः सदृक्षासः प्रतिसदृक्षास एतदात् एतादृश्च संहितासो नो अभ्यसभरसो मरुतो जन्मे अस्मिन् स्वतमांशतघासी च सन्तपनश्च गृहमेधी च क्रीडी च शाकी चोच्चेधी इन्द्रं दैवीर्विशो मरुतो नुवर्त्मानो भवन्यथेन्द्रं दैवीर्विशो मरुतो नुवर्त्मानो भवन् एवमिमं जयमानं दैवीश्च विशो मानुभिश्च